हरि ओम। मंगलाचरणं कुर्मः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणे, विद्यारंभं करिष्यामि सिद्धिर्भवतु मे सदा। तेनाक्षरसमाम्नायम् अधिगम्य महेश्वरात्, कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं, पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा। ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्, वन्दे संस्कृतमातरम्। हरिः ओम, नमो नमः सर्वेभ्यः। अस्माभिः वर्णविचारः दृष्टः। तत्र वर्णानां प्रकाराः, तत्र किं किं दृष्टं? स्वरः, व्यञ्जनं तथा स्वरादि। तथा तेषु प्रत्येकस्य प्रकाराः अपि दृष्टाः। यथा स्वराणां ह्रस्वस्वरः, दीर्घस्वरः तथा प्लुतस्वरः। व्यञ्जनानाम् अपि यथा स्पर्शव्यञ्जनम्, अन्धस्थव्यञ्जनं तथा उष्मव्यञ्जनम् इति दृष्टम्। ततः अपि एकः इतोपि अधिकं प्रकारं कठोरव्यञ्जनं, मृदुव्यञ्जनं तथा अनुनासिकव्यञ्जनम्। एतानि अपि व्यञ्जनानि अस्माभिः दृष्टानि। स्वरादेः प्रकारद्वयम्, अनुस्वारः तथा विसर्गः। तत्पश्चात् अस्माभिः सन्धि आरब्ध सन्धि प्रकरणम् आरब्धं। तत्र स्वरसन्धिः, व्यञ्जनसन्धिः तथा विसर्गसन्धिः एते प्रकारत्रयम्। प्रथमः अस्ति स्वरसन्धिः। तस्य स्लाइड् दर्शयामि। अधुना स्वरसन्धेः प्रथमः प्रकारः अस्ति यणसन्धिः। तस्य सूत्रमस्ति इको यनचि। इति सूत्रम्। अर्थः कः इति चेत् इकः स्थाने यन् स्यात् अचि संहितायां विषये। इकः नाम कश्चित् प्रत्याहारः। कः वक्तुं शक्यते? इक् इति प्रत्याहारे कति वर्णाः आगच्छन्ति? लिटि भगिनी भवती वदतु। इ उ ऋ लृ। इ उ ऋ लृ। तथा यण् प्रत्याहारे कति आगच्छन्ति? अन्नपूर्णी भगिनी अस्ति वा अत्र? य र व ल। य व र ल। हयवर ट्लण् माहेश्वर सूत्राणि अस्माभिः दृष्टानि। अचि इति प्रत्याहारे कति वर्णाः? लिटि भगिनी। अच् सर्वे स्वराः। समीचीनं। अधुना अर्थः द्रष्टव्यः। इकः स्थाने यन् स्यात् अचि नाम यदा पदस्य अन्ते यदा इक् भवति। इक् नाम इ उ ऋ लृ एतेषु कश्चित् एकः पदस्य अन्ते स्यात्। तस्य पुरतः अचि स्यात्। अचि नाम स्वरः स्यात्, कश्चित् स्वरः। तदा किं भवति? इकः स्थाने यन् इति आदेशः भवति।
यण् आदेशः भवति। अधुना उदाहरणं पश्यतु। प्रथमम् उदाहरणं प्रीति अर्थः इति उदाहरणं। तत्र प्रथमस्य पदस्य अन्ते किम् अस्ति? प्रीति इत्यत्र इकार तकार मध्ये इ अस्ति खलु। तद् अनन्तरं द्वितीये पदे प्रथमाक्षरम् अस्ति अ। अधुना पश्यतु, प्रीति इत्यत्र इ वर्तते। हाँ, इकारः इक् इति प्रत्याहारे आगच्छति। अधुना अर्थः इत्यत्र अ इति अच् प्रत्याहारे आगच्छति। अधुना किं भविष्यति? इकः स्थाने यन् भविष्यति। अधुना अत्र इ इति इकारः आसीत्, इति वर्णः आसीत्, तस्य स्थाने यनादेशः प्राप्तः। अधुना यण् इति प्रत्याहारे य व र ल एते चत्वारः सन्ति खलु। तेषु एकः कश्चित् आदेशः कर्तव्यः। तर्हि अत्र कः आदेशः भविष्यति? इकारस्य स्थाने यकारः भविष्यति। यकारः। किमर्थं? किमर्थं व न भविष्यति, वकारः न भवति, र न भवति, ल न भवति? तस्य कृते किमपि कारणं वा? स्थानप्रयत्नसाम्यात्। स्थानस्थसाम्यात् आम् अस्ति, स्थानप्रयत्न। इकारस्य स्थानं किम्? सूत्रं दृष्टं खलु अस्माभिः। तालु। तालु सूत्रं किं स्मरति वा? इचुयशानां तुल्यस्य प्रयत्नं सवर्णं। न अधुना अहम् इकारस्य स्थानं दृष्टवान्। इचुयशानां तालु। इचुयशानां तालु। साधु साधु, सम्यक्। इचुयशानां तालु। अधुना इकारस्य अपि स्थानमस्ति तालु, तालव्य। इ इति तालव्य, तालव्यः। तथा यकारः अपि तालव्यः वर्णः। अतः अत्र यः तकार उत्तर इकारः वर्तते तस्य स्थाने य इति आदेशः भविष्यति। तर्हि प्रीत्यर्थः इति रूपं प्रीत्यर्थः। तत्र यकार हलन्त्यं तस्य मध्ये अकारः प्रविशति। तर्हि य पूर्णः भविष्यति, प्रीत्यर्थः इति रूपं सिद्धम्। अवगतं खलु? अधुना पश्यन्तु, एकम् उदाहरणं वदन्तु। लिटि भगिनी भवती वदतु। इत्यत्र यदि अपि अत्र किं भवति? इकार यदि इकारस्य स्थाने इकारः अस्ति, अनन्तरम् अ इति स्वरः, अच् इति किं भविष्यति? यकारस्य आदेशः। य इति आदेशः भवति। तर्हि यद्यपि इति रूपं सिद्धम्। अग्रिमम् उदाहरणम् अन्नपूर्णी भगिनी वदिष्यति। धातृ अधिकम् अंशः इति स्थिते तत्र धातृ इत्यस्य ऋकारः अन्ते वर्तते। तत् इक् मध्ये आगच्छति। उत्तरम् अंशः इत्यत्र अकारः वर्तते, तत् अच् मध्ये आगच्छति, अच् प्रत्याहारे। अतः अत्र इको यणचि इति सूत्रेण इक् स्थाने यण् भवति अचि परे। तत्र ऋकारस्य स्थाने रेफः भवति, किन्तु प्रयत्नसाम्यात्, अतः धात्रंशः इति रूपं भवति। स्थानमपि समानमेव। ऋकारस्य स्थानं मूर्धा, रकारस्य स्थानमपि मूर्धा। अतः अस्तु, एतद् अस्माभिः दृष्टम् उदाहरणं। धातृ अंशः, धातृंशः। अधुना एकं सुभाषितं पश्यामः। हे हेरम्ब किमम्ब रोदिषि कथं कर्णौ लुठति अग्निभुः किं ते स्कन्दः विचेष्टितं मम पुरा संख्या कृता चक्षुषा इति सुभाषितम्।
कथं तस्य अन्वयः भवति एतत् सर्वं द्रष्टव्यं। हे हेरम्ब अत्र हेरम्ब इत्यत्र का विभक्ति अस्ति? संबोधन संबोधनमस्ति खलु। हे हेरम्ब, हेरम्ब इत्युक्ते गणेशः। अधुना अम्बा पार्वती माता पृच्छति हे हेरम्ब, तर्हि गणेशः वदति, हेरम्बः वदति किम् अम्ब, किं माता, किं मातः, किम् अम्ब इति। तर्हि अम्बा वदति रोदिषि कथं, किमर्थं भवान् रोदति न रोदति। तर्हि सः गणेशः वदति कर्णौ लुठति अग्निभूः, अग्निभूः मम कर्णौ लुठति इति वदति। अग्निभूः, अग्निभूः इत्युक्ते कार्तिकेय भगवान्। कार्तिकेय भगवान् मम कर्णौ लुठति। अधुना पश्यतु, अधुना माता अपि कुपिता जाता। गणेशः तु बालकः, किन्तु कार्तिकेय तु तस्य अग्रजः, तथापि सः गणेशस्य कर्णौ लुठति, अतः सा कुपिता जाता। अधुना सा वदति किं ते स्कन्दविचेष्टितं, किं त्वया एतादृशं कृतं, एतादृशं विचेष्टितं। तदा सः वदति मम पुरा संख्या कृता चक्षुषा। सः अपि वदति एषः गणेशः, गणेशः अपि विचित्रः अस्ति। स तु तेन किं कृतं गणेशेन, गणेशेन मम संख्या कृता। अधुना पश्यतु, अग्निभूः तस्य एकं नाम अस्ति षडानन। अधुना षडानन इति नाम, षड् आनन, प्रत्येकस्य आननस्य कति नेत्राणि भवन्ति? 12 द्वे नेत्रे। तर्हि षडानन नेत्राणि कति भविष्यन्ति? 12। अधुना गणेशेन किं कृतं? तस्य पुरतः 1 2 3 4 5 6 7 8 9 10 11 12 एतादृशं संख्या कृता। अधुना यः कोऽपि एतादृशं कृतिं करोति चेत् सः तु कुप्यति, कोपः भवति खलु। अधुना सः कुपितः। अधुना तस्य उत्तरं किम् आगच्छति? तस्य कृते कः वदिष्यति? तत्र गणेशः किं वदिष्यति इति अग्रिमं सन्धिप्रकारे, अग्रिमे सन्धिप्रकारे वयं पश्यामः। एतद् उदाहरणानि भवन्तः पश्यन्तु। अग्रिमः सन्धिप्रकारः अस्ति गुणादेशः सन्धिः। गुणादेशः आद्गुणः इति सूत्रम्। आद्गुणः इति सूत्रम्। तस्य अर्थः कः? अवर्णात् अचिपरे पूर्वपरयोः गुण एकादेशः स्यात् इति अर्थः। किं स्यात्? प्रथमस्य पदस्य अन्ते अवर्ण स्यात्। अ नाम अ स्यात् वा आ स्यात्, ह्रस्व अकार स्यात् वा दीर्घ आकार स्यात्। यदि तस्य पुरतः यदि अच् आगच्छति, अच् नाम स्वरः, कश्चित् स्वरः आगच्छति, तदा उभयोः स्थाने वा पूर्वपरयोः स्थाने एकः गुण आदेशः स्यात्। स्यात् वा भवति वा किमपि। तर्हि अत्र पदस्य अन्ते अस्ति आ, अत्र अस्ति इ। तर्हि उभयोः स्थाने एतेषु एकः आदेशः, गुणः आदेशः भविष्यति। अ इत्यस्य स्थानम् अस्ति कण्ठः, इ इत्यस्य स्थानम् अस्ति तालु। अकुह विसर्जनीयानां कण्ठः, इचुयशानां तालुः, इचुयशानां तालु। तर्हि अत्र किं, कः आदेशः भवति? अत्र एकारः।
एकारः यतो हि अकारस्य स्थानं कण्ठः इकारस्य तालु तर्हि अत्र एकारस्य अपि स्थानं कण्ठतालु एदयोः कण्ठतालु उक्तैः अस्तु एतानि उदाहरणानि अस्माभिः दृष्टानि। अधुना केवलं सुभाषितं वदामि। अभिवादनशीलस्य नित्यं वृद्धोपसेविनः चत्वारि तस्य वर्धन्ते आयुर्विद्या यशो बलम्। अधुना अभिवादनशीलस्य यस्य अभिवादन इति शीलः वर्तते तस्य पुरुषस्य नित्यं वृद्धोपसेविनः तथा अभिवादनशीलस्य चत्वारि वर्धन्ते तस्य चत्वारि वर्धन्ते। चत्वारि नाम आयुः विद्या यशः बलम् एतानि चत्वारि तस्य वर्धन्ते इति अर्थः। अधुना पश्यन्तु अत्र कुत्रचित् आद्गुणः इति अभवत्। वक्तुं शक्यते वा कुत्र अभवत्? आद्गुणः कुत्रचित् अस्ति, तस्य उदाहरणं गुणादेशस्य कुत्रचित् उदाहरणम् अस्ति अत्र। वृद्धोपसेविनः तत्र पदविच्छेदः कथं भवति? वृद्ध उपसेविनः। सम्यक्। अत्रापि प्रष्टव्यमासीत् किन्तु अहं विस्मृतवान्। अत्र कुत्र अस्ति जनादेशः? लुटति अग्निभूः। अत्र तु रक्तवर्णीय दृश्यते। अधुना अन्नपूर्ण्या दृष्टं सर्वं। वर्ण न तत्र यकारः अस्ति। अस्तु, अहं जानामि भवती कॉपी न करोति। अत्र एकः सन्देहः अस्ति। वदतु। 19 स्लाइड 19। अत्र वदतु। अत्र वर्धन्ते आयुर्विद्या इति अस्ति। तत्र लोपः शाकल्यस्य इति सूत्रस्य प्रवृत्तिः अस्ति वा? भवति। लोपशाकल्यस्य न पश्यन्तु। तथा भवति। प्रथमं तत्र यचो यवायावः आगच्छति। यचो यवायावेन एतेन सूत्रेण किं भवति? ऐ इत्याख्यः। तद् अनन्तरं लोपशाकल्यं। तदनन्तरं लोपशाकल्यस्य इति स्यात्। तर्हि वर्धन्त आयु वा लोपशाकल्यस्य यचो यवायावः कर्तुं शक्यते। तर्हि वर्धन्तयायुर्विद्या एतादृशमपि भवति। अत्र अशि लोपः शाकल्यस्य इत्यत्र अशि इति वर्तते। अशि परे अशि नाम तत्र अश् इति वर्तते खलु। ह्रस्वं दीर्घं किमपि स्यात्। अ इति वर्णः अग्रे अस्ति खलु। तत्र अ मध्ये ह्रस्वः स्यात् वा दीर्घः स्यात् उभयपि साधु। अत्र आ अस्ति खलु, तर्हि भविष्यति। अत्रापि भविष्यति लोपशाकल्यस्य। अस्तु। अग्रिमम् सूत्रं वृद्धिरेचि इति सूत्रम्। अर्थः कः? आत् एचि परे पूर्वपरयोः वृद्धि एकादेशः स्यात्। वृद्धिः एकादेशः स्यात् वा वृद्धिरेकादेशः स्यात् इति वक्तुं शक्यते। उदाहरण अर्थः अवगतं? किं स्यात्? आत्। आत् नाम ह्रस्व अकारः वा दीर्घ अकारः पदस्य अन्ते स्यात्।
तस्य पुरतः एचि स्यात्। एचि नाम ए ऐ ओ औ और ए ओ ऐ औ एतादृशं यदि माहेश्वरसूत्रं पठितं तर्हि ए ओम ऐ औच्। अधुना उदाहरणं पश्यन्तु। अत्र एकः इति उदाहरणम्। अत्र किमस्ति पदस्य अन्ते लिटि भगिनी? तस्य पुरतः ए अस्ति। अत्र गुणादेशः प्राप्नोति वा? हाँ, किन्तु तस्य बाधकम् एतत् सूत्रम्। अनेन सूत्रेण गुणः बाध्यते। एतत् सूत्रं गुणापवादम्। पश्यन्तु, अत्र एचि इति उक्तम्, अतः अत्र वृद्धिः भवति। तर्हि अ अस्ति, अत्र अ अस्ति कण्ठस्थानीयवर्ण, अ इति कण्ठस्थानीयवर्ण। तथा एकार अस्य स्थानमस्ति कण्ठतालु इति वक्तव्यम्। सूत्रं स्मर्यते वा? एदैतोः तुल्यस्य प्रयत्नं सवर्णं। तदपि तत् सूत्र नास्ति, तद् भाष्यमस्ति खलु। क्षम्यताम् अन्नपूर्णे। अस्तु, तुल्यस्य प्रयत्नं सवर्णम् इति अस्ति तत्र भाष्ये। सम्यक् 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 उक्तम्। अहं किमपि जानामि भवन्तः। तस्मिन् सूत्रे एतत् सर्वं वर्णनम् आगच्छति। तत्र एतादृशं कथितमस्ति अकुह विसर्जनीयानां कण्ठः इचूयशानां तालुः, एतत् सर्वम् उक्तम्। अहं तु तं सूत्रमेव वदिष्यामि, यतोहि किम् अन्यत् नाम दातुं शक्यते। तर्हि यथा सूत्र उच्यते तदपि सूत्ररूपेण एव स्थितः खलु। कु नाम कख गगङ्ग, तर्हि सूत्रमेव जातं तदपि। यत्र सर्वं किं भवति, सूत्रम् इत्युक्ते किम्? अल्पाक्षरम्, असन्दिग्धं, सारवद् विश्वतोमुखं, तदपि सूत्रमेव जातम्। अस्तु, किमस्ति? एदैतोः कण्ठतालु, तर्हि एकारस्य स्थानमस्ति कण्ठतालु। अधुना आदेशाः सन्ति, वृद्धि आदेशाः सन्ति, आ ऐ तथा औ। एतेषु अत्र कः आगच्छति? क भवति? ऐ भवति, यतोहि तस्य कण्ठतालु इति स्थानसाम्यात् अत्र ऐ इति आदेशः भविष्यति। तर्हि अत्रैकः इति रूपम्। अन्यानि उदाहरणानि दृष्टानि, अतः पुनरावर्तनं मास्तु। सुभाषितं पश्यामः। श्रोत्रं श्रुतेनैव न कुण्डलेन, दानेन पानिर्न तु कङ्कनेन, विभाति कायः खलु सज्जनानां, परोपकारेण न चन्दनेन। अस्य अर्थः कः? तर्हि अत्र क्रियापदं द्रष्टव्यं। वक्तुं शक्यते वा केनचित्? कया उच्यते? विभाति। विभाति। विभाति इत्यस्य अर्थः अस्ति शोभते। शोभते, प्रकाशते, विभाति। विभाति इति अस्ति। किं विभाति? कायः विभाति। कायः खलु विभाति। केषां? केषां कायः विभाति? केषाञ्चित् विभाति खलु। सज्जनानां, सज्जनानां कायः विभाति। एतादृशः अन्वयः कर्तव्यः। प्रथमं क्रियापदं द्रष्टव्यं। यदा क्रियापदं लभ्यते तदा कर्ता अपि लभ्यते। यतोहि अत्र ति इति प्रत्ययः अस्ति, तत्र प्रथमपुरुषः एकवचनम्, अतः कर्ता अपि प्रथमपुरुषम् एकवचनम् एतदृशम् उपलभ्यते। विभाति कायः। केषां कायः? सज्जनानां कायः। अधुना
तर्हि अपि एका आकांक्षा जायते। का आकांक्षा? केन केन कायः विभाति, केन सज्जनानां कायः विभाति। तर्हि अत्र उक्तं परोपकारेण सज्जनानां कायः विभाति। परोपकारेण खलु, न तु चन्दनेन। चन्दनेन सज्जनानां कायः न विभाति। अधुना अत्र नहि निंदा ज्ञाय वर्तते। श्रुतं पूर्वं नहि निंदा, नहि निंदा इति कश्चित् न्यायः। नेति अनेन नेति किं नेति नेति इति उच्यते तद्वा तत् अत्र किं एतत् भवति? यः विहितः विषयः तस्य स्तुति क्रियते। अन्यस्य निंदा निंदार्थं नास्ति। वस्तुतः अत्र चन्दनेन इति यत् पदमस्ति, चन्दनेन सज्जनानां कायः न विभाति, यत् एतादृशम् उक्तं तस्य चन्दनस्य अत्र निंदा नास्ति, किन्तु परोपकारस्य स्तुतिः कृता अस्ति। अत्र परोपकारस्य स्तुति कृता अस्ति। चन्दनेन तु विभाति एव, किन्तु अत्र परोपकारः विशेषदृष्ट्या उच्यमानः अस्ति खलु। तर्हि एकम् अस्माकं वाक्यं जातम्। अधुना पश्यन्तु, अत्र समासः अपि वा? कुत्र? अहं न जानामि। परोपकारेण न चन्दनेन अत्र न, अत्र तु न। पश्यन्तु, अन्यत् वाक्यं पश्यामः। अन्यं वाक्यं पश्यामः एतादृशं स्वरूपम्। अन्यत् वाक्यम् एतदपि भविष्यति, अन्यद् वाक्यम् एतादृशं भवति। श्रोत्रं श्रुतेन एव विभाति। विभाति इति क्रियापदं यदस्ति न, तत् सर्वत्र गच्छति। अहं पूर्वम् उक्तवान्, नहि देहली दीपन्याय, सः अपि कश्चित् न्यायः। तेन न्यायेन किं भवति? यदि दीपः वर्तते, सः दीपः यदि देहल्यां स्थाप्यते, तस्य प्रकाशः गृहे अपि भवति, बहिर्देशे अपि भवति। तादृश अस्य स्थिति। एतत् क्रियापदं प्रत्येकेन वाक्येन सह गच्छति। अधुना किं? श्रोत्रं सज्जनानां श्रोत्रं श्रुतेन विभाति, न कुण्डलेन। सज्जनानां श्रोत्रं कुण्डलेन न विभाति। एतादृशमपि वाक्यं कर्तुं शक्यते। श्रोत्रं नाम कर्णः। सज्जनानां पाणिः, पाणिः नाम हस्तः, दानेन विभाति। दानेन विभाति, न तु कङ्कनेन। सज्जनानां पाणिः कङ्कनेन न विभाति इति सुभाषितस्य अर्थः। किमर्थम् अत्र अहं वदामि? अनेन किं भविष्यति? सुभाषितं स्यात् वा श्लोकः स्यात्, तस्य अन्वयः कथं कर्तव्यः, तस्य ज्ञानं भविष्यति। अधुना मम समीपे 10 निमेषाः सन्ति। अस्तु, समापयामि। अत्र सन्धिप्रकारः कुत्र दृश्यते? वृद्धि श्रुतेनैव। श्रुतेनैव, सम्यक्। तर्हि अवगतम्। अग्रे सरामि। अत्र अकस्सवर्णे दीर्घः इति सूत्रं। सन्धेः नाम अस्ति सवर्ण दीर्घसन्धि, दीर्घादेशः इति अपि उच्यते। अकस्सवर्णे दीर्घः इति सूत्रम्। अत्र अपि गुणापवादसूत्रं, गुणस्य अपवादं करोति। अर्थः कः? अकस्सवर्णे अचिपरे पूर्वपरयोः दीर्घ एकादेशः स्यात्। अक इत्युक्ते अ, इ, उ, ऋ, लु एते पञ्चवर्ण। अकः तस्य पुरतः सवर्णः स्यात्। अधुना अन्नपूर्ण्या उक्तं किं सूत्रं? तुल्यास्य प्रयत्नं सवर्णम्, अनेन सवर्णसंज्ञा क्रियते। तर्हि तस्य पुरतः यदि अ आगच्छति वा आ आगच्छति, इ
इत्यस्य पुरतः इ ह्रस्व इकार तथा दीर्घ इकारः, उ इत्यस्य पुरतः उ ह्रस्व उकार तथा दीर्घ उकार आगच्छति, रु इत्यस्य पुरतः ह्रस्व वा दीर्घ उकारः आगच्छति, तदा तयोः उभयोः स्थाने दीर्घ आदेशः भवति। तत्र प्रत्येकेषु वर्णेषु दीर्घ दीर्घकः आ इ उ रु एते दीर्घस्वराः ते भविष्यन्ति खलु। उदाहरणं हिम इत्यत्र मकार उत्तराकारः, तस्य पुरतः आकार, तर्हि उभयोः स्थाने कः आदेशः? दीर्घ आदेशः भवति। तर्हि तत्र आ इति आदेशः। हिमालयः, एतत् सर्वम् अस्माभिः दृष्टम्। अधुना अत्र प्रहेलिका अस्ति। मुखे कृष्णा, मुखे कृष्णा न काकस्त्री, द्विजिह्वा न च सर्पिणी, व्यक्ताक्षरास्मि मौनास्मि, तव कोशेऽस्मि कास्म्यहम्। मुखे मुखे कृष्णास्मि, मम मुखं कृष्णवर्णीयः, कृष्णवर्णीयं, किन्तु अहं काकस्त्री नास्मि, अहं काकस्य पत्नी नास्मि। मम जिह्वाद्वयं, किन्तु अहं सर्पिणी अपि नास्मि। व्यक्त अक्षरा अस्मि, व्यक्ता अक्षरा अस्मि, किन्तु मौना अस्मि। तव कोशे अस्मि, अहं तव कोशे भवामि, का अस्मि अहं? किम् उत्तरं लभ्यते? अन्नपूर्णे भवती वदतु, किं स्यात् अत्र? उत्तरं किं स्यात्? लेखनी। लेखनी, सम्यक् उक्तं। लेखनी, सा लेखनी मुखे कृष्णा भवति, किन्तु सा काकस्त्री नास्ति, तस्य द्वे जिह्वे, किन्तु सा सर्पिणी अपि नास्ति। सा व्यक्ताक्षरा, किन्तु मौना भवति खलु। सा सर्वदैव कोशे भवति, कोशे पॉकेट मध्ये भवति, किन्तु एतत् सर्वम् उक्तं खलु। का अस्मि अहम् इत्युक्ते सा लेखनी। इत्यत्र शीघ्रं शीघ्रं वदन्तु, किं कुत्र कुत्र सन्धि जाता? अन्नपूर्णी। व्यक्ता अक्षरा अस्मि। सम्यक्। अधुना व्यक्ता अधिकम् अक्षरा अधिकम् अस्मि। मौना अस्मि, मौना अस्मि इत्यत्र। अस्तु, अग्रे सरामः। 5 निमिषम्। अग्रिमः सन्धि प्रकारः अयादि आदेशः सन्धि। यचो यवा यावः इति सूत्रम्। तस्य अर्थः कः? यचः क्रमात् अय औ आय आव एते स्युः अचि परे। यच् इत्यत्र ए ऐ ओ औ एते वर्णाः, तेषां पुरतः यदि स्वरः भवति तदा तेषां स्थाने क्रमात् अय औ आय आव एते आदेशाः खलु। उदाहरणं ने इत्यत्र एकारः वर्तते, तस्य पुरतः स्वरः अ इति वर्तते। अधुना किं भविष्यति? अत्र एकारस्य स्थाने अय भविष्यति खलु। तर्हि नयन, नयनम् इति रूपम्। अत्र द्विवारं लिखितं, तत् मार्जयामि। तत् प्रथमे सन्धि प्रकारे तत् सुभाषितं दृष्टं खलु। कर्णौ लुठति अग्निभुः, हेरम्ब, हेरम्ब किमम्ब, तत्सर्वं दृष्टं। तस्य उत्तरार्धः नैतत् ते अपि उचितं गजास्य, हे गजास्य, हे गणेशः, एतत् ते न उचितं विचेष्टितं। एतत् तु सम्यक् नास्ति, वर्तनं सम्यक् नास्ति। तदा सः वदति चरितं नास, हे गजस्य नाम गणेशः। अधुना गणेशः किं वदति? चरितं नासा मिमिते अम्ब, हे अम्ब मे नासा, नासा नाम सुण्ड, गणेशस्य सुण्ड वर्तते खलु। नासा मिमिते, मिमिते नाम नापना, to measure. You can understand English also. To measure. That now गणेशः तस्य नासा वर्तते, नासा मिमिते, अतः सः क्रुद्धः जातः।
अतः तेन संख्या कृता आसीत्। एतद् अधुना श्रुतम्। अधुना किम् अभवत्? तावेवं सहसा विलोक्य हसितव्यग्रा शिवः पातु वः, सा पार्वती तौ दृष्टवती। तौ उभौ दृष्टवती। तदा सहसा विलोक्य, तौ विलोक्य दृष्ट्वा इति अर्थः। हसितौ व्यग्राः, सा हसितमुखा जाता। तेन पार्वत्या अत्र सन्धिप्रकारः यचो यावायावः कुत्र वर्तते? तावेवं तौ एवम् इत्यत्र। अस्तु, अहम् अग्रे सरामि। एकनिमेषात् अग्रिमः प्रकारः पश्यामः, द्रक्ष्यते अस्माभिः। पूर्वरूपसन्धिः सूत्रमस्ति एङ्गः पदान्तादति इति सूत्रम्। अर्थः कः? पदान्तात् एङ्गः स्यात्। एङ्गः नाम ओङ्, एकारः तथा ओकारः। तस्य पुरतः अति स्यात्। अति नाम ह्रस्व अकारः। ह्रस्व अकार एव खलु, ह्रस्व अकार। तदा पूर्वरूपमेकादेशः स्यात्। तदा अकारस्य पूर्वरूप एकादेशः भवति। अत्र उदाहरणं हरे अव इत्यत्र रकार मध्ये एकार वर्तते। सः एकारः एङ् प्रत्याहारे आगच्छति। ए ओङ् इति उक्तं खलु, तस्य पुरतः ह्रस्व आकारः स्यात्। एतत् सर्वम् अत्र प्राप्तम्। अधुना किं भविष्यति? एषः अकारः पूर्वरूप भवति। तर्हि एतादृशं स्थितिः। एतादृशा स्थितिः अत्र हरेव कृष्णोव। गीतायाः श्लोकः अच्छेद्योऽयमदाह्योऽयम् अक्लेद्यो शोष्य एव च नित्यः सर्वगतस्थाणुः अचलोऽयं सनातनः। एतत्तु ज्ञातं, सर्वं दृष्टम्। अधुना लोपशाकल्यस्य पुनः एकवारं पश्यामः। लोपशाकल्यस्य सूत्रमस्ति लोपशाकल्यस्य। अर्थः कः? अवर्णपूर्वयोः पदान्तयोः यवयोः लोपो वा अशिपरे लोपः भवति, किन्तु वा नाम विकल्पेन अशिपरे सति। अत्र पश्यन्तु। अधुना यदा अयादि आदेशः क्रियते तदा अये औ इति आगच्छन्ति, इति आदेशाः भवन्ति। अये औ आय आव। किन्तु इत्यत्र किं स्वीकरणीयं? य व तस्य लोपः कर्तव्यः। उदाहरणं किं? हरे इह। अत्र अग्रे किं स्यात्? अनयोः उभयोः अग्रे स्यात् अश्। तदा अनयोः लोपः भवति। हरे इह इत्यत्र अयादि आदेशः कृतः। तत्र एकारस्य स्थाने अय इति आदेशः। अशि परे अस्ति, यकारस्य पूर्वं ह्रस्व अकारः, तथा यकारस्य लोपः। हर इह विकल्पेन भवति चेत् हर इह उभेपि साधु। उदाहरणं प्रलपन् विसृजन् गृह्णन्